पूजा ओम महेश्वराय नम पादो पूजयामि ओम ईश्वराय नम जम पूजयामि ओम कामाय नम जानुनी पूजयामि ओम हराय नम पूजयामि ओम त्रिपुरांतकाय नम गुह पूजयामि ओम भवाय नम पूजयामि ओम गंगाधराय नम नाभि पूजयामि ॐ महादेवाय नमः बुद्रं पूजयामि ॐ पशुपतये नमः हृदयं पूजयामि ॐ पिनाकिने नमः हस्तं पूजयामि ॐ शिवाय नमः भुजो पूजयामि ॐ शितिकण्ठाय नमः कण्ठं पूजयामि ॐ विरूपाक्षाय नमः मुखपूजयामि ॐ त्रिनेत्राय नमः नेत्रे पूजयामि ओम त्रिनेत्राय नमः नेत्राणि पूजयामि ओम रुद्राय नमः ललाटं पूजयामि ओम श्वराय नमः शिरः पूजयामि ओम शर्वाय नमः

शिवाय परमात्मने नमः कर्पूरगौरं करनावतारं संसारतारं भुजगेन्द्रहारं सदा वसन्तं हृदयारविन्दे ಭವಂ ಭವಾ ಸಹಿತ ನಮಾ ಓಂ ಊರ್ಧ್ ನಮಃ ಊರ್ಧ್ವಲಿಂಗಾಯ ನಮಃ ಓಂ ಹಿರಣ್ಯಾ ಹಿರಣ್ಯಲಿಂಗಾ ನಮಃ ಓಂ ಸುರ್ಣಾಯ ಸುವರ್ಣಿಂಗಾ ನಮಃ ಓಂ ದಿವ್ಯಾ ದಿವ್ಯಲಿಂಗಾ ನಮಃ ಓಂ ಭವಾ ನಮಃ ಭಲಿಂಗಾಯ ನಮಃ ಓಂ ಜ್ವಾ ನಮಃ ಜ್ವಾಂಗಾ ನಮಃ ಓಂ ಆತ್ಮನ್ಯೇ ನಮಃ ಆತ್ಮಲಿಂಗಾಯ ನಮಃ परमाय नमः परमलिङ्गाय नमः ॐ नमः पार्वतपतये नमः ॐ नमः शिवाय नमः ॐ शिवाय नमः ॐ शम्भवे नमः ॐ शशिशेखराय नमः ॐ महेश्वराय नमः ॐ पिनाकिने नमः ॐ वासुदेवाय नमः ॐ विरूपाक्षाय नमः ॐ नीललोहिताय नमः ॐ शूलपाण्ये नमः ॐ विष्णुवल्लभाय नमः ॐ अम्बिकानादाय नमः ॐ भक्तवच्चलाय नमः ॐ शर्वाय नमः ॐ शिदिकण्ठाय नमः ॐ मुग्राय नमः ॐ कामर्ये नमः ॐ गङ्गाधराय नमः ॐ कालकालाय नमः ॐ भीमाय नमः ॐ मृगप्राण्ये नमः ॐ कैलासवासिन्ये नमः ॐ कठोराय नमः ॐ ृशङ्काय नमः ॐ भस्मदूलितविग्रहाय नमः ॐ सर्वमयाय नमः ॐ मणीश्वराय नमः ॐ परमात्मन्ये नमः ॐ हविषस्त्ये नमः ॐ सोमाय नमः ॐ सदाशिवाय नमः ॐ वीरभद्राय नमः ॐ कपर्दिन्ये नमः ॐ शङ्कराय नमः ॐ कट्वाङ्गिन्ये नमः ॐ शिपिविष्टाय नमः ओम श्री कंटा नम ओं भवाय नम ओं त्रिलोकेशा नम ओं शिवप्रिया नम ओं कपालिन्े नम ओं अंधकासुरसुदनाय नम ओं ललाटाक्षा नम ओं कृपाणिधे नम ओं परशुहस्ताय नम ओं जटाधराय नम ओं कविछिन्े नम ओं त्रिपुरांतकाय नम ओं ऋषभरूढ़ाय नम ओं सोम प्रियाय नम त्रयमूर्ते नम ॐ सर्वज्ञाय नमः ॐ सोमसूर्याग्निलोचनाय नमः ॐ यज्ञमयाय नमः ॐ नमों नमः ॐ विश्वेश्वराय नमः ॐ गणनादाय नमः ॐ नमः ॐ दुर्धराशाय नमः ॐ गिरीशाय नमः ॐ भुजङ्गभूषणाय नमः ॐ गिरिध्वरिन्ये नमः ॐ कृतिवासस्ये नमः ॐ भगवते नमः ॐ मृत्युञ्जयाय नमः ॐ जगद्व्यापिन्ये नमः ओम व्योम केशा नम ओं चार्विक्रमाय नम ओम भूतपते नम ओं महिर्भुदुनियाय नम ओम अष्टमूर्ते नम ओं सात्विकाय नम ओं शुद्ध विग्रहाय नम ओं शाश्विताय नम ओम अचा नम ओम मृढ़ाय नम ओं देवाय नम ओं अज्ञा नम ओं पुष्पिदे नम ओं ओं दक्षद्वर नम ओं भगनेत्रिदे नमो साहसाक्षा नम ఓం అపవర్గప్రాద నమోం తారకాయ నమ ఓం హిరణ్యరేతాయ నమ ఓం వర్గాయ నమ ఓం గిరిప్రియాయ నమ పురరాత ఓం ప్రమదారియ నమ ఓం సూక్ష్మతనవే నమ ఓం జగద్గురువే నమ ओम महासेन जनकाय नम ओम रुद्राय नम ओम स्थान ओम दिगंबराय नम ओम अनेकाे नम ओम शुद्ध विग्रहाय नम ओं खंडपरशु नम ओम पाश विमोचकाय नम ओं पशुपते नम ओं महादेवाय नम ओं अव्यग्राय नम ओम हराय नम ओं सहस्रपादे नम ओं अनंतकाय नम ओम परमेश ॐ मङ्गलं भगवान् मङ्गलं मङ्गलं शम्भुमङ्गलम् मङ्गलम् ऋषभध्वजामङ्गलम् मङ्गलं भक्तवत्सल भक्तवात्सलमङ्गल हर महादेव शम्भो शङ्कर शिवा अष्टोत्तरशतनामवळि पुष्प पूजां समर्पयामि ॐ नमः शिवाय नमः हरर महादेव शम्भो शङ्कर कैलासवास पार्वतीपरमेश्वर चरणारविन्दार्पणमस्तु अष्टोत्तरशतनामवळि పూజాం రుద్రకౌచం ఎంతో శక్తివంతమైనది అయ్య శ్రీ రుద్రకౌచోత్రమ్ర దూర్వాస ఋషి అనుష్టాపచాంద్రయబం రుద్రో ద ॐ बीजं ह्रीं शक्तिः क्रों कीलकं ममा मनोभीष्टं सिद्धर्दे जप विनियोगः हमृत्यादि षडैर षडङ्गा अन्यासः ध्यानं शान्तं पद्मासनस्तं शशिधरं मकुटं पञ्चव्रक्तं त्रिनेत्रं शूलं वज्रं च खड्गं परशुमा दक्षभागे वाहनन्तम् षडानां प्रलयम् आहुतं वहं साकुशं वामवागे नानालङ्कारयुक्तं स्फटिकमणि पार्वतीश नमामि दूर्वास उवाच प्रणम्यं शिरसा देवं स्वयं परमेश्वरम् एकं सर्वगतं देवं सर्वदेवामयं विभुम्

कर्ण यो पात मे शंभुर शंभुर्ना नासिका सदा शिव वाघीश पा मे जिह्वा मोष्ट पावांबिका पति श्रीकंठ पा मे ग्रीवां बाहुच्च वै पिनाका दृत हृदय मे महादेवो ईश्वरो नाभिङ्कटिं सवक्षश्च पातु शर्वा उमापतिः बाहुमध्यान्तरं चैवं सूक्ष्मरूपा सदाशिवः सर्वं रक्षतो सर्वेशो गात्री गात्राणि चायदक्रमं वज्रशक्तिधरं चैवं पाशमङ्कुशादरं तदा गण्डशूलादरं नित्यं रक्षतु त्रिदेश्वरः ಪ್ರಸ್ಥು ಪದೇ ವೃಕ್ಷ ಮೂಲತಟೇ ಸಂಧ್ಯಾ ನಿರು ಶೀತೋಷ್ಟು ಹೀನ ದ್ರೂಮಕಂಟಕೆ ನಿರ್ಮನುಷೇ ಮೃಷಭರುದ್ರಕವಚಂ ಪವಿತ್ರಶನ महादेव प्रसादूर्वासो मुनि कल्पितं ममाख्यातिं समासेन भयं विन्द्यते कविचित् प्रप्रोणते परमारोग्यं पुण्यं मायुष्यवर्धनं विद्याद् लभते विद्यां धनार्दलभते धनं कन्यार्थ लभते कन्यं भयाविन्द्यते कविचित् अपुत्रो लभते पुत्रं मोक्षादि मोक्षम् त्राहि त्राहि महादेवा त्राहि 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 ममा पार्वती नादा त्राहि माम त्रिपुरांतका पाशा अंकटवांगदी दिव्यास्त्रम त्रिशूलम रुद्रमेवचा नमस्करोमि देवस्य त्राहि ममा जगदीश्वरा शत्रु मध्ये सभा मध्ये ग्राम मध्ये गृहांतरे

अस्य रुद्रलोकं च गतिं श्रीरुद्रलोकं सः गच्छतोन् गच्छतोन्मा इति श्रीस्कान्दपुराणे दूर्वासप्रोक्तं श्रीरुद्रकवचम् ॐ नमः शिवाय नमः शिवार्पणमस्तु ఎంత కష్టపడినా జీవితంలో పైకి రాలేకపోతున్నామని చింతిస్తున్నారా అంతు చిక్కని ఆరో అనారోగ్య సమస్యలతో బాధపడుతున్న రుణ బాధలతో బాధపడుతున్న అనునిత్యం శక్తివంతమైన ఈ శివ పంచాక్షరి స్తోత్రం ఎవరైతే పఠిస్తారో తప్పకుండా వాళ్ళకి ధన సమృద్ధి ఆరోగ్యము అన్నీ సిద్ధిస్తాయి అపారమైన శివకృప కటాక్షము సిద్ధిస్తుంది ॐ नमः शिवाय ॐ नमः शिवाय ॐ नमः शिवाय नमः शिवाय नागेन्द्रहाराय त्रिलोचनाय भस्माङ्गराय माहेश्वराय नित्याय शुद्धाय दिगम्बराय तस्मै नकाराय नमः शिवाय ॐ नमः शिवाय ॐ नमः शिवाय ॐ नमः शिवाय ॐ नमः शिवाय मन्दाकिनी चर्चिताय नन्दीश्वरा प्रमदानादा महेश्वराय मंदारमुख्या बहुपुष्पसुपूजिता शिवाय ओं नम ओम नम शिवाय ओम नम शिवाय नम शिवाय ओं नम ओम नम शिवाय नम शिवाय शिवाय गौरी वदनाब्ज वृन्द सूर्याय दक्षरणाशकाय श्रीनीलकण्ठाय वृषभध्वजाय तस्मै शिकाराय नमः शिवाय ॐ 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 नमः शिवाय वसिष्ठकुम्भोद्भवगौतमार्या न्द्रदेवताचित्तशेखराय चन्दार्कवैश्वानरलोचनाय तस्मै वकाराय नमः शिवाय ॐ नमः शिवाय ॐ नमः शिवाय ॐ नमः शिवाय ॐ नम शिवाय ॐ नमः शिवाय ॐ नमः शिवाय यज्ञस्वरूपाय जटाधराय पिनाकहस्ताय सनातनाय दिव्याय देवाय दिगम्बराय तस्मै अकाराय नमः शिवाय ॐ नम शिवाय ॐ नम शिवाय नम शिवाय नम शिवाय ॐ नम शिवाय नम शिवाय ॐ नमः शिवाय पाञ्चाक्षरमिदं पुण्यं या पटे त्वं सन्निधौ शिवलोकमवाप्नोति शिवेन सह ఎంతో శక్తివంతమైన ద్వాదశ జ్యోతిర్లింగాలు అంటే పన్నెండు స్వయంభు జ్యోతిర్లింగాలను ఒక నామాలు ఏమిటో తెలుసుకుందాం శౌర రాష్ట్ర సోమనాథం చ శ్రీశైల మల్లికార్జునం ముజయాణం మహంకాల ఓంకారం మమలేశ్వరం केदारां हिमुत्पुष्टम् डाकिनीनाम् भीमशङ्करम् नागेशं द्वारकावने सेतुबन्धे तु रामेशं वारणासन्तु विश्वेशम् त्रयम्बकङ्गौतमीतटे वैद्यनाथे चित्रभौमं नागेशन्दारकावने सेतुबन्देतुरामेशं वृष्णेषु विशालयम् एतत्यानि ज्योतिर्लिङ्ग नरसप्तजन्मं कृतपापसंस्मरणं विनिश्यते ॐ नमः शिवाय नमः